भयसं दधाति व्यनच्च शस्ति सन्तेः नवन्तः प्रभृतावदेषु वेक्कतुमपि वृञ्जन्ति भूरिद्भिर्यदेते त्रिं भवन्त्योमाः स्वादो स्वादी स्वादुना सृजासमदस्वमधुमधुनाभिजोधि इति चिन्नुत्पाधनाजयन्तं रणे रणे अनुवदन्ति विप्राः ओजीयशुष्मिन् स्थिरमादानश्वमात्पादबन्धुरेवासः कशोकाः प्रजावजंसाः सद्महेरनेषु प्रपश्यन्तो युधेन्यानि भूरि चोदजामितायुधावचोभिः सन्ते शशामि ब्रह्मणावजांसि निदद्दधिषेवारे परे च यस्मिन्नाभिधावा साधुरोने आस्था भजतमातरं विगत्वमता जन्मतकर्वराणि भूरि स्तुष्पवर्ष्मन् पुरवर्त्मानं समर्भ्वानविनतममाप्तमाप्त्यानाम् आदर्शदिशमसा भूर्यो जाप्तसक्षति प्रतिमानं पृथिव्याः इमा ब्रह्म बृहद्देवक्रणवदिन्द्राय शोषमग्निजस्वर्षाः महो गोत्रस्य क्षयति स्वराजातुरश्चिद्विश्वामन्नमत्तपस्वान् एवा महान् बृहद्देवो अथर्वावोचत्स्वां तन्वा आमिन्द्रमेव स्वसारो मादरिद्भारि अरिप्रे हिन्वन्ति चैने शवासा उद्धयन्ति च चित्रं देवानां केतुरनीकं ज्योतिष्मान् प्रतिशः सूर्यमुद्यन् दिवाकरोदिद्युम्नैस्तमांसि विश्वातारी दुरितानि शुक्रः चित्रं